हरि ओम श्री गुरुभ्यो नमः। भगवद गीता पंचदशो अध्यायः श्लोकम् इरंडु। अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुण प्रवृद्धा विषय प्रबाला गुण प्रवृद्धा विषय प्रबाला अधश्च मूलान्यनुसंततानि अधश्च मूलान्यनुसंततानि कर्मानुबंधीनि मनुष्यलोके कर्मानुबंधीनि मनुष्यलोके अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुण प्रवृद्धा विषय प्रबालाः अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुण प्रवृद्धा विषय प्रबालाः अधश्च मूलान्यनुसंततानि कर्मानुबंधीनि मनुष्यलोके अधश्च मूलान्यनुसंततानि कर्मानुबंधीनि मनुष्यलोके अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुण प्रवृद्धा विषय प्रबालाः अधश्च मूलान्यनुसंततानि कर्मानुबंधीनि मनुष्यलोके